गङ्गणेशाय नमः। कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यामस्तु कत्रिभुवन शिवाभ्यां हृदि पुनर्भवाभ्याम् आनन्द पुरदनुभवाभ्यां न तिर्यम् गलन्ति शम्भो त्वच्चरितसरितः किल्बिषरजो दलन्ति धीकुल्या सरनिषु पतन्ति विजयताम् दिशन्ति संसारभ्रमण परितापोपशमनम् वसन्ति मच्चेतो हृदभुवि शिवानन्दलहरी त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुर्गहारं मृगधरं महादेवं देवं मयि सदय भावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधा क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीनामपि निकटभाजामसुलभम् चिरं याचे शम्भो शिव तव पदाम्भोज भजनम् स्मृतौ शास्त्रे वैद्ये शकुनकविता गानफणितौ पुराणे मन्त्रे वा स्तुतिनटन हास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञा प्रतितकृपया पालय विभो घटो वा मृत्पिण्डो वाप्यनुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनं वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भुर्भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जी निवसतु वचस्तोत्रफणितौ करच्चाभ्यर्चायां श्रुतिरपि कथा कर्णनविधौ तव ध्याने बुद्धिर्नयन युगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः यथा बुद्धिशुक्तौ रजतमिति काचाश्मनिमणिः जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलं तथा देवभ्रान्त्या भजति भवधन्यं जडजनो महादेवेशं त्वां मनसि च नमत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः समर्प्येकं चेतः सरसिज मुमानाथ भवते सुखेनावस्थातुं जनैः न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं मशकदा पशुत्वं कीटत्वं भवतु विहगत्वादि जननं सदा त्वत्पादाब्जस्मरण परमानन्दल हरि विहारासक्तं चेद् हृदयमिह किं तेन वपुषा।